श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। वाग्देव्यै नमः। ॐ आतून इन्द्रक्षुमन्तम् चित्रं ग्राभं सङ्गृभाज महाहस्ती दक्षिणेन विद्माहित्वा तु विकूर्मिन्तु विदेष्णन्तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेवानमर्ता आसोदित्सन्तम् भीमन्नगां वारयन्ते एतोन्विन्द्रं स्तवामेषानं वस्वस्वराजम् न राधसामर्धिषन्नः प्रस्तोषदुपगासि शश्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसंयेन प्रमृषा इन्द्रमानो वसोर्निर्भाक् उपक्रमस्व भरधृषता धृष्णो जनानाम् अदाशूष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षूजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् निषुसीदगणपते गणेषु त्वा आहुर्विप्रतमं कवीनाम् न ऋते त्वत्क्रियते किञ्चनारे महामर्कं मघवन् चित्रमर्च अभिख्यानो मघवन्नाधमानान् सखे बोधिवसुपते सखीनाम् रणं कृधिरणकृत्सत्यशुष्मा भक्ते चिदा भजा राजे अस्मान् ॐ शान्तिः शान्तिः शान्तिः।